चंडिकायै अथ देव्या कवचम्। ओम अस्य श्री चंडी कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवता अंगन्यासोक्त मातरो बीजम् दिग्बन्ध देवतास्तत्त्वम् श्री जगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ओम नमः चंडिकायै। मार्कण्डेय उवाच ओम यद्गुह्यम् परमम् लोके सर्वरक्षाकरम् नृणाम् यन्न कस्यचिदाख्यातम् तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमम् विप्र सर्वभूतोपकारकम् देव्यास्तु कवचम् पुण्यम् तच्छृणुष्व महामुनि मुने। प्रथमम् शैलपुत्री च द्वितीयम् ब्रह्मचारिणी तृतीयम् चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चकम् स्कन्दमातेति षष्ठम् कात्यायनीति च सप्तमम् कालरात्रीति महागौरीति चाष्टमम् नवमम् सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणम् गताः न तेषाम् जायते किञ्चित् अश्वम् रणसङ्कटे नापदम् तस्य पश्यामि शोकदुःखभयम् नहि यैस्तु भक्त्या स्मृता नूनम् तेषाम् वृद्धिः प्रजायते ये त्वाम् स्मरन्ति देवेशि रक्षसे तान्न संशयः। प्रेतसंस्थातु चामुण्डा वाराही महिषासना ऐन्द्रियगजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शितिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरण सौभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः शङ्खम् चक्रम् गदाम् शक्तिम् हलम् च मुसलायुधम् केटकम् तोमरम् चैव परशुम् पाशमेव च कुन्तायुधम् त्रिशूलम् च शार्ङ्गमायुधमुत्तमम् दैत्यानाम् देहनाशाय भक्तानाम् अव्याय च धारयन्त्यायुधानित्थम् देवानाम् च हिताय वै। नमस्तेस्तु महारौद्रे महाघोर पराक्रमे महाबले महोत्साहे महाभय विनाशिनी त्राहिमाम् देवी दुष्प्रेक्ष्ये शत्रूणाम् भयवर्धिनी तात्याम् रक्षतु मामैन्द्री आग्नेय्याम् अग्निदेवता दक्षिणे वतु वाराही नैऋत्याम् खड्गधारिणी प्रतीच्याम् वारुणी रक्षेदु वायव्याम् मृगवाहिनी उदित्याम् पातु कौमारी ऐशान्याम् शूलधारिणी ऊर्ध्वम् ब्रह्माणि मे रक्षेदधस्ताद् वैष्णवी तथा एवम् दश दिशो रक्षेच्चामुण्डा शववाहना जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे च पराजिता शिखामुद्योतनी रक्षेदुमा मूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेदि यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायाम् सुगन्धा च उत्तरोष्ठे च चर्चिका अग्रे चामृत्कला जिह्वायाम् च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकाम् चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकम् रक्षेतु वाचं मे सर्वमङ्गला ग्रीवायाम् भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकाम् नलकूबरी स्कन्धयो खड्गनी रक्षेत् बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलीषु च नखाञ्चूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी तनौ रक्षेन् महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यम् गुह्येश्वरी तथा पूतना कामिका मेढ्रम् गुदे महिकवाहिनी कट्याम् भगवती रक्षेत् जानूनी विन्ध्यवासिनी जङ्गे महाबला रक्षेत् सर्वकाम् प्रदायिनी गुल्फयोर्नारसिंहे च पादपृष्ठे तु तैजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तलवासिनी नखान् दंष्ट्राकराली च केशाश्चैवोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचम् वागीश्वरी तथा रक्तमज्जावसानमांसान्यस्ति मेधांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तम् च मुक्तेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी लखज्वालाम् अवेद्या सर्वसन्धिषु शुक्रम् ब्रह्माणि मे रक्षेच्छायाम् शक्लेश्वरी तथा अहङ्कारम् मनोबुद्धिम् रक्षेन् मे धर्मधारिणी
प्राणापानौ तथा व्यानम् उदानम् च समानकम् वज्रहस्ता च मे रक्षेत् प्राणम् कल्याणशोभनाम् रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वम् रजस्तमश्चैव रक्षेन्नारायणी सदा आयुः रक्षतु वाराही धर्मम् रक्षतु वैष्णवी यशः कीर्तिम् च लक्ष्मीम् च धनम् विद्याम् च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन् महालक्ष्मीर् भार्याम् रक्षतु भैरवी पन्थानम् सुप्ता रक्षेत् मार्गम् क्षेम करी तथा राजद्वारे महालक्ष्मीर् विद्या सर्वतश्चता रक्षाहीनम् तु यतस्थानम् वर्जितम् कवचेन तु तत्सर्वम् रक्ष मे देवी जयन्ती पापनाशिनी पदमेकम् न गच्छेत्तु यदिच्छेच्छ्वमात्मनः कवचेनावृतो नित्यम् यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजया सर्वकामिका यम् यम् चिन्तयते कामम् तम् तम् प्राप्नोति निश्चितम् परमैश्वर्यमतुलम् प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामे स्वपराजितः त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् इदम् तु दिव्या कवचम् देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यम् त्रिसन्ध्यम् श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेद् वर्षशतम् साग्रम् अपमृत्युर्विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरम् जङ्गमम् चैव कृत्रिमम् चापि यद्विषम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपदेशिका राजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेतालाः कुष्माण्डा भैरवादयः नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरम् परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीम् चण्डीम् कृत्वा तु कवचम् पुरा यावद्भूमण्डलम् दत्ते शैलवनकाननम् तावत् तिष्ठति मेदिन्याम् सन्ततिः पुत्रपौत्रिकी देहान्ते परमम् स्थानम् यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यम् महामाया प्रसादकः लभते परमम् रूपम् शिवेन सह मोदते ओम् अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुः ऋषिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बाप्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगः ॐ नमः चण्डिकायै मार्कण्डेय उवाच ॐ जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा दात्री स्वाहा स्वधा नमोऽस्तुते जय त्वम् देवी चामुण्डे जय भूतार्तिहारिणि जय सर्वगते देवी कालरात्रि नमोऽस्तुते मधुकैटभ विद्रावि विधात्री वरदे नमः रूपम् देहि जयम् देहि यशो देहि दुषो जहि महिषासुरनिर्णासी भक्तानाम् सुखदे नमः रूपम् देहि जयम् देहि यशो देहि दुषो जहि रक्तबीज बधे देवी चण्डमुण्ड विनाशिनी रूपम् देहि जयम् देहि यशो देहि दुषो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी रूपम् देहि जयम् देहि यशो देहि दुषो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपम् देहि जयम् देहि यशो देहि दुषो जहि अचिन्त्य रूपचरिते सर्वशत्रुविनाशिनी रूपम् देहि जयम् देहि यशो देहि दुषो जहि गतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपम् देहि जयम् देहि यशो देहि दुषो जहि सुवद्भ्यो भक्तिपूर्वम् त्वाम् चण्डिके व्याधिनाशिनी रूपम् देहि जयम् देहि यशो देहि दुषो जहि चण्डिके सततम् ये त्वाम् अर्चयन्ति भक्तितः रूपम् देहि जयम् देहि यशो देहि दुषो जहि देहि सौभाग्यम् आरोग्यम् देहि मे परमम् सुखम् रूपम् देहि जयम् देहि यशो देहि दुषो जहि विधेहि दुषिताम् नाशम् विधेहि बलमुच्चकैः रूपम् देहि जयम् देहि यशो देहि दुषो जहि विधेहि देवि कल्याणम् विधेहि परमाम् श्रियम् रूपम् देहि जयम् देहि यशो देहि दुषो जहि सुरासुरशिरोरत्नो निगृष्टचरणम्बिके रूपम् देहि जयम् देहि यशो देहि दुषो जहि विद्यावन्तम् यशस्वन्तम् लक्ष्मीवन्तम् जनम् कुरु रूपम् देहि जयम् देहि यशो देहि दुषो जहि
प्रचंड दैत्य दर्पग्ने चंडिके प्रणताय में रूपम देहि जयं देहि यशो देहि दिशो जयि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी रूपम देहि जयं देहि यशो देहि दिशो जयि कृष्णेन संस्तुते देवी शश्वद्भक्त्या सदाम्बिके रूपम देहि जयं देहि यशो देहि दिशो जयि हिमाचल सुतानाथ संस्तुते परमेश्वरी रूपम देहि जयं देहि यशो देहि दिशो जयि इंद्राणी पति सद्भाव पूजिते परमेश्वरी रूपम देहि जयं देहि यशो देहि दिशो प्रचंड दोर्दंड दैत्य दर्प विनाशनी रूपम देहि जयं देहि यशो देहि दिशो जयि देवी भक्त जनोद्दाम दत्तानंदो दयंबिके रूपम देहि जयं देहि यशो देहि दिशो जयि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्ग संसार सागरस्य कुलोद्भवामिदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः चतुसप्तशती संख्या वरमाप्नोति संपदाम् ओम अथ कीलकम् ओम अस्य श्री कीलक मंत्रस्य शिव ऋषिः अनुष्टुप् छन्दः श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थम् सप्तशती पाठाङ्गत्वेन जपे विनियोग ओम नमः चण्डिकायै मार्कण्डेय उवाच ओम विशुद्ध ज्ञान देहाय त्रिवेदी दिव्य चक्षुषे श्रेय प्राप्ति निमित्ताय नमः सोमार्धधारिणे कर्मे तद्विदानि विजानीयान् मंत्राणामभिकीलकम् सोऽपि क्षेममवाप्नोति सततं जाप्य तत्पर सिद्धन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकम् समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमामहरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् स्तोत्रं वै चण्डिकायास्तु तस्य गुप्तं चकारस समाप्तिर्नति पुण्यस्य तां यथावन्नियन्त्रणाम् सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहिता ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति चित्तमरूपेण कीलेन महादेवेन कीलितम् यो निष्कीलां विधायेनां नित्यं जपति संस्कृतं स सिद्धः सगणः सोऽपि गन्धर्वो जायते नरः न चैवाप्यर्थस्य भयं क्वापि यः जायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य पूर्वीक न कुर्वाणो विनश्यति तो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादि चेत् किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यकैव भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्य सम्पदः शत्रुहानिः परो मोक्षः स्तूयते सा न किं जनैः ओम् इति ओम अथ वेदोक्तरात्रिसूक्तम् ओम रात्रि व्यक्त्यदायति पुरत्रा देव्यक्षवी विश्वा अधिश्रियोदिता पूर्वत्या अमर्त्या निवतो देव्युद्वतः ज्योतिषा बाधते तमः निरुष्टसारमस्कृतो हसं देव्यायति अपे दुहासते तमः सानो अद्य यस्या वयं निते यामन्न विद्महि वृक्षे नवस्तिं वय निग्रामासु अविक्षत निपद्वन्तो निपक्षिणः निश्चेना षष्टिदर्शिन यावयावृत्यं विकं यवैस्तेन मूर्मि यथानः सुतरा भव उमा तेऽपि षत्तमः कृष्णं व्यक्तमस्थित मुखारिणेव यातय उपते गायिवाकरं वृक्पद्वितर्दिवा रात्रि सोमं न युज्युषे ॐ तन्त्रोक्तरात्रिसुक्तम् ओम विश्वेश्वरीं जगद्धात्रं स्थितंगारकारिणीं निद्रां भगवतीं विष्णोरतलां ते सप्तभो ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं हीव खट्कारस्वरात्मिका सुधा त्वमक्षरी नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषता त्वमेव सन्ध्या सावित्री त्वं देवी जननी त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत् सृज्यते जगत् त्वयैतत् पाल्यते देवी समत्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोश्च जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभागिनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा
तम श्रेष्ठम ईश्वरिष्ठम हृष्टम बुद्धिर्बोध लक्षणा लज्जा पुष्टि तथा तुष्टि तम शांति तम शांति क्षांतिरेव च खड्गिनी शूलिनी घोरा गदनी चक्रिणी तथा शंकिनी चापनी बाण भुषुंडी परिघायुधा सौम्या सौम्यतरा शेष सौम्यभ्यस्त्वति सुंदरी परा पराणाम परमा त्वमेव परमेश्वरी यच्च किंचित् क्वचिद्वस्तु सत्सद्वाखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पाप्यति यो जगत् सुनिद्रावशं नीता कस्त्वां स्तोतुमेश्वर विष्णुः शरीरग्रहणम् अमीशानमेव च कारितास्ते यतो कस्त्वां कस्तोतं शक्तिमान् भवेत् तात्मित्थं प्रभावैश्वैरुदारैर्देवी सुस्तुता मोह्यैतो दुराधर्षावसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधस्य क्रियतामस्य हन्तुमेतौ महासुरौ इति रात्रिसूक्तम्। ॐ देव्यथर्वशीर्षम् श्री ॐ सर्वे वै देवा देवीम् उक्तस्थौ काचित् त्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च अहम् आनन्दानानन्दो अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहम् अखिलं जगत् वेदोऽहम् अवेदोऽहम् विद्याहम् अविद्याहम् अजाहम् अनजाहम् अधस्तूर्ध्वं च तिर्यक्ताहम् अहं रुद्रेभिः वसुभिश्चरामि अहम् आदित्यैरुतविश्वदेवैः अहम् मित्रावरुणाबुभौ बिभर्मि अहमिन्द्राग्नि अहमश्विनाबुभौ अहम् सोमम् त्वष्टारम् पूषणम् भगम् ददामि अहम् विष्णुम् उरुक्रमम् ब्रह्माणम् उत प्रजापतिम् ददामि अहम् ददामि द्रविणम् हविस्मते सुप्राव्ये यजमानाय सुन्वते अहम् राष्ट्री सङ्गमनी वसूनाम् चिकितुषी प्रथमा यज्ञानाम् अहम् शुभे पितरम् अस्य मूर्धन् मम योनिरपस्वन्तः समुद्रे ज एवम् वेद स दैवीम् सम्पद्माप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततम् नमः नमः प्रकृत्यै भद्रायै नीताः प्रणतास्मताम् कामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीम् शरणम् प्रपद्यामहे असुरान्नासीत्यै ते नमः देवीम् वाचमर्यन्त देवास्ताम् विश्वरूपा पशवो वदन्ति सा नो मन्द्रेकमूर्ध्वम् दुहाना धेनुर्भागस्मानुपतु सुष्टुतैतु कालरात्रिम् ब्रह्मस्तुताम् वैष्णवीम् स्कन्दमातरम् सरस्वतीम् अदितिम् दक्षद्वितरम् नमामः पावनाम् शिवाम् महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदितिर्यजनिश्च दक्षजा दुहिता तव ताम् देवा अन्नुजायन्त भद्रा अमृतबन्धव कामो योनिः कमला वज्रपाणिर्गुहा सा मातरिश्वा भ्रमेन्द्र पुनर्गुहा सकला माया च कुरुत्येका विश्वमाता दिव्यम् एषात्मशक्तिः एषा विश्वविमोहिनी पाशाङ्कुशधनुर्वाणधरा एषा श्रीमहाविद्या य एवं वेद स शोकम् तरति नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषैकादश रुद्रः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमपाः सोमपाश्च सैषा यातु दाना असुरा रक्षांसि पिशाचा यक्षा सिद्धाः सैषा सत्वरजस्तमांसि सैषा ब्रह्म विष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमन्वः सैषा ग्रह नक्षत्र ज्योतिंसि कलाकाष्ठादिकालरूपिणी तामाम् प्रणौमि नित्यम् पापहारिणीम् देवीम् भुक्तिमुक्तिप्रदायिनीम् अनन्ताम् विजयाम् शुद्धाम् शरण्याम् शिवदाम् शिवाम् द्व्यधिकारसंयुक्तम् वीतिहोत्रसमन्वितम् अर्धेन्दुलसितम् देव्या बीजम् सर्वार्थसाधकम् एवमेकाक्षरम् ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशय वाङ्माया ब्रह्मसूस्तस्मात् षष्ठम् वक्त्रसमन्वितम् सूर्यो वाम् श्रोत्रबिन्दु संयुक्तास्तात् तृतीयकः नारायणेन सम्मिश्रो वायुश्चाधर्युक्तः विच्चेन वार्णपूर्णः स्यान् महदानन्द दायकः हृतपुण्डरीकमध्यस्थाम् प्रातः सूर्यसमप्रभाम् पाशाङ्कुशधराम् सौम्याम् वरदाभयहस्तकाम् त्रिनेत्राम् रक्तवसनाम् भक्तकाम् दुधाम् भजे नमामि त्वाम् महादेवीम् महाभयविनाशिनीम् महादुर्गप्रशमनीम् महाकारुण्यरूपिणीम् यस्याः स्वरूपम् ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यम् नोपलक्ष्यते तस्मादुच्यते अलक्ष्या
यस्या जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अतएवोच्यते अज्ञेयानन्ता लक्ष्याजैका नैकेति लक्ष्याजैका मंत्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरं नास्ति शैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचार विघातिनीं नमामि भवभीतोऽहं संसारार्णवतारणम् इदमथर्वशीर्षं जोदीते स पञ्चाथर्वशीर्ष फलमाप्नोति इदमथर्वशीर्षम् अज्ञात्वा योर्चां स्थापयति लक्ष्यं त्यक्त्वापि सोर्चा सिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरश्चर्या विधिः स्मृतः 10 वारं पठेद्यस्तु सद्यः पापैः प्रमुच्यते महादुर्गाणि तरति महादेव देव्या प्रसादतः सायम् अभियानो दिवसकृतं पापं नाशयति रात्रधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निशीथे तुरीयसन्ध्यायां जप्त्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमाशून्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति सः महामृत्युं तरति ज एवं वेद इत्युपनिषत् श्री दुर्गायै नमः। अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः विनियोगः। ओम प्रथम चरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदः स्वरूपम् श्री महाकाली प्रत्यर्थे प्रथम चरित्र पाठे विनियोगः। खड्गम् चक्रगदेषु चापपरिघान् शूलम् भुषुण्डी शिरः शङ्खम् सन्ददति करैस्त्रिणैनाम् सर्वाङ्गभूषावृताम् नीलास्वद्युति मास्य पाददशकाम् सेवे महाकालिकाम् यामस्तौ स्वपिते हरौ कबलजो हन्तुम् मधुम् कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूरितनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिम् विस्तराद्गतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णस्तनयो रविः स्वारोच्यन्तरे पूर्वम् चैत्रवंशसमुद्भवः पुरुषो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजापुत्राणि वौरसान् बभूवुः शत्रवो भूपाः मूला विध्वंसिनस्तदा तस्य तैरवधियुद्धम् अचप्रबलदण्डिनः न्यूनैरपि शतैर्युद्धे मूला विध्वंसिभिर्जितः ततः सपुर्मायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागैश्चैस्तदा प्रबलारिभिः आमात्यैर्बलिभिर्दुष्टैः दुर्बलस्य दुरात्मभिः कोशो बलम् चापहृतम् तत्रापि सपुरे ततो मृगया व्याजेन कृतस्वाम्यः स भूपतिः एकाकी है मारुह्य जगाम गहनम् वनम् स तत्रासमद्राक्षिद्विजवर्धस मेधसः प्रशान्त स्वापदाकीर्णम् मुनिशिष्योपशोभितम् तस्थौ कञ्चित् सकालम् च मुनिना तेन सत्कृत इतश्चेतश्च विचरस्तस्मिन् मुनिवराश्रमे यो चिन्तयत्तदा तत्र ममत्वा कष्टचेतनः मत्पूर्वैः पालितम् पूर्वम् मया हीनम् पुरमितत् मद्वृत्त्यैः तैरसद्वृत्तैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मद मम वैरिवशम् यातः कान् भोगानुपलक्ष्यते एवमानुगता नित्यम् प्रसादधनभोजने अनुवृत्तिम् ध्रुवम् तेद्य पूर्वम् चन्यमहीकृताम् असम्यग् व्ययशीलैस्तैः पूर्वद्भिः सत्त्वम् व्ययम् अन्तितः शौचदुःखेन क्षयम् कोशो गमिष्यति एतच्चान्यच्च सत्त्वम् चिन्तयामास पार्थिवः तत्र विप्रश्रमाभ्यासे वैश्यमेकम् ददर्श सपृष्टस्तेन कस्त्वम् भो हेतुश्चागमने प्रकः स शोकैव कस्मात्त्वम् दुर्मना इव लक्ष्यते इत्याकर्णवचस्तस्य भूपतेः प्रणयोदितम्
प्रत्युवासतं वैश्य प्रश्नयावनतो नृपम्। वैश्य उवाच समाधिर्नामं वैश्योऽहम् उत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थिता किन्नु तेषां गृहे क्षेमम् अक्षेमं किं नु साम्प्रतं कथं ते किन्नु सद्वृत्ता दुर्वृत्ताः किन्नु मे सुताः। राजोवाच ये निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतस्तेऽहम् अनुबध्नाति मानसम्। वैश्यवाच एवमेतद्यथा प्राह भवान् अस्मद्गतं वच किं करोमि न बध्नाति मम निष्ठुरतां मनः। जहि सन्तज्य पितृस्नेहन् धनलुब्धे निराकृता पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः। किमेतन्नाभिजानामि जानन्नपि महामते यत् प्रेम कवनं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मरस्यं च जायते करोमि किं यन्न मनस्ते स्वप्रीतेषु निष्ठुरम्। मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नां वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा तु तौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथा काश्चित् चक्रतुर्वैश्य पार्थिवौ। राजोवाच भगवस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय न मे मनसः चित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गे स्वकुलस्यपि जानतो विभाग्यस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्दारैः भृत्यैस्ततोज्झितः स्वजनेन च सन्त्यक्तः तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावक्तत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागायन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्तस्य मूढता। ऋतिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभागा याति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचित् रात्रावन्धाः तथा परे केचित् दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टया ज्ञानिनो मनुजा सत्यं किन्तु ते न हि केवलं यतो हि ज्ञानिनः सर्वे पक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्ततो भयो ज्ञानेऽपि सदुपश्चेतान् पतङ्गान् छावचन्तुषु अनुमोक्षाद्तान् मोहात् पीड्यमानान् अपेक्षुधा मानसामर्जव्याघ्र साविलासासुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किन्न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातितः महामाया प्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगज्ञानिनामपि चेतांसि देवी भगवती हिता बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरं तैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धुहेतुश्च सर्वेश्वरेश्वरी। राजोवाच भगवन् काहि सा देवी महामायेति जाम्बवानुब्रवीति कथमुत्पन्ना सा कर्मस्याश्च किं द्विज यत्प्रभावात् सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर। ऋतिरुवाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यविधीयते योगनिद्रां यदा विष्णुर्जगत्ते कारणवीकृते आस्तीर्यशेषमव्यत्कल्पान्ते भगवान् प्रभु तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतो हन्तुं ब्रह्माणमुद्यतो सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापति दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनार्थाय हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं निद्रां भगवतीं विष्णो प्रतुलां तेजसा प्रभुः। ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वं हि बखट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये सुधा मात्रात्मिका तथा अर्धमात्रास्तथा नित्यायानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत् सृज्यते जगत् त्वयैतत् पाल्यते देवी त्वमत्यन्ते च सर्वदा
विशिष्टौ सृष्टिरूपा त्वं स्वरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्ति जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभागिनी कालरात्रिर्महारात्रिर्मोरात्रिश्च दारुणा त्वं श्रेष्ठम् ईश्वरिस्त्वं हरिस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्ति क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रनी तथा शङ्खिनी चापिनी बाणाभूषणी परिघायुधा सौम्या सौम्यतरा श्वेता सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद् वस्तु सद्वाकिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा तया त्वया जगत्स्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमीश्वर विष्णोः शरीरग्रहणम् आमेशानमेव च कारितास्ति यतोस्तस्त्वां स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावयस्वै दुरारैर्देवी सस्तुता मोहयैतौ दुराधर्ता वसुरौ मधुकैतवौ प्रबोधं श्रीलक्ष्मणं नुर्यतामस्ति